ॐ श्री गणेशाय नमः। अथ श्री मोहिनीराजध्यानम्। कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां
शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकर्णां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकर्णां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके
सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभीपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभीपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत्
ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां
गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवां कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवां कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके
सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत्
ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभीपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभीपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां
गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके
सद्रत्नाङ्कितचारु दिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवां कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभीपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारु दिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवां कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभीपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारु दिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत्
ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां
गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकर्णां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकर्णां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिध्रुवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके
सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयोक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेवया सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च
निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं कालाम्भोश्वरकज्जलान्द्रिरुचिरां माहेन्द्रनीलाप्रदां पदमस्थां नयनाम्बुजद्वययुतां पीताम्बरां वेष्टितां पीनो अत्तुङ्कुचां कण्ठोज्ज्वलां कौस्तुभां श्रीवत्साङ्कितवक्षिरां सुजघनां गम्भीरनाभिपरां शङ्खं चक्रमथाममृतस्य कलशं खड्गा च दोर्भिर्धृता मूरपीनपयोधरां सुनमितां गम्भीरनाभिकटीं विद्युदवर्णसुसूक्ष्मदिव्यविलसत् पीताम्बरालङ्कृतां सौवर्णेन सुनिर्मितां मणिमयीं रत्नाढ्यकाञ्चीधृतां ध्यायेत् कोटिरविप्रभासुतिलकां लम्बालकां मस्तके सद्रत्नाङ्कितचारुदिव्यविलसत् केयूरयुक्तां शुभां शुभ्रां पदमदलां यताक्षियुगलां नासाग्रमुक्ताफलां कर्णाक्रान्तसुकुण्डलां स्मितमुखे कण्ठे च मुक्तावलीं भक्ताभीष्टफलप्रदानकरणां वाञ्छेव या सङ्गति भक्तान्याति निरन्तरं करुणया नारायणीं संस्मरेत् ध्यानाद्यच्च निमङ्गलं च परमं पुत्रादिसम्पत्श्रियं पश्चादच्च धनागमं सुखकरं द्युते च मुक्तिद्रिवं